अथ वक्ष्यामि कवचम् गोपालस्य जगद्गुरोः यस्य स्मरणमात्रेण जीवन्मुक्तो भवेन्नरः। शृणु देवी प्रवक्ष्यामि सावधानावधारय। नारदोऽस्य ऋषिर्देवी छन्दोनुष्टुमुदाहृतम्। देवता बालकृष्णश्च चतुर्वर्गप्रदायकः। शिरो मे बालकृष्णश्च पातु नित्यम् मम श्रुति। नारायणः पातु कण्ठम् गोपीवर्यः कपोलकम्। नासिके मधुहा पातु चक्षुषी नन्दनन्दनः। जनार्दनः पातु दन्तान् अधरम् माधवस्तथा। उद्घोषम् पातु वाराः चिरुकम् केशिसूदनः। हृदयम् गोपिकानाथो नाभिम् सेतुप्रदः सदा। हस्तौ गोवर्धनवरः पादौ पीताम्बरोऽवतु। कराङ्गुली श्रीधरो मे पादाङ्गुली कृपामयः। लिङ्गम् पातु वदापाणिर् पादक्रीडा मनोरमः। जगन्नाथः पातु पूर्वम् श्रीरामोऽवतु पश्चिमम्। उत्तरम् कैटभारिश्च दक्षिणम् हनुमत्प्रभुः। आग्नेयाम् पातु गोविन्दो नैऋत्याम् पातु केशवः। वायव्याम् पातु दैत्यारी ऐशान्याम् गोपनन्दनः। ऊर्ध्वम् पातु रणपाली अधः कैटवमर्दनः। शयानम् पातु पूतात्मा गतौ पातु श्रियः पतिः। शेषः पातु निरालम्बे जाग्रदाहेयमाम् पतिः। भोजने केशिहा पातु कृष्णः सर्वाङ्गसन्धिषु। गणनाथो निशानाथो दिवानाथो दिनक्षये। गिरिरेकरितम् दिव्यम् कवचम् परमाधुरम्। यः पठे नित्यमेवेदम् कवचम् प्रयतो नरः। तस्याशु विपदो देवी नश्यन्ति रिपुसङ्घतः। अनन्ते गोपालचरणम् प्राप्नोति परमेश्वरी। त्रिसन्ध्यमेकसन्ध्यम् वा या पठे शृणुयादपि। तत्सर्वदूरमानाथ परिपाति चतुर्भुजः। यत्कृत्वा हि महादेवी लभते वाञ्छितम् फलम्। इति श्रीनारदपञ्चरात्रे ज्ञानामृतसारे चतुर्थरात्रे गोपालकवचम् नाम। श्रीमद्गोपीजनवल्लभाय नमः। ॐ अस्य श्रीगोपालस्तोत्रमन्त्रस्य श्रीनारदर्षिः अनुष्टुप् छन्दः। श्रीकृष्णः परमात्मा देवता। श्रीकृष्णप्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। सजलजलजनीलम् दर्शितोदारशीलम् करधृतनिशैलम् वेणुवाद्ये रसालम् व्रजजनकुलपालम् कानीकेनलोलम् तरुणतुलसीमालम् नौमि गोपालबालम्। नौमि गोपालबालम्। नौमि गोपालबालम्। नारद उवाच नदीननीरदश्याम नीलेन्दीवरलोचनम् देवकी नन्दनम् वन्दे कृष्णम् गोपालरूपिणम्। ईश्वरबर्हदलोद्बद्ध नीलकुन्तलमण्डितम् कदम्बकुसुमोद्भासि वनमालाविभूषितम्। गन्धमण्डलसंलग्न चलत्काञ्चनकुण्डलम् स्थूलमुक्ताफलोधार हारद्योतितवक्षसम्
हेमाङ्गलतुलाकोटि किरीटोज्ज्वलविग्रहम् मन्दमारुतसंशोभि वलिताम्बरसञ्चयम् रुचिरोषपुरन्यस्त वंशी मधुरनिस्वनम् लसद्गोपालिका चेतो मोहयन्तम् मुहुर्मुहुर् वल्लभीवरणाम्भोज मधुपानमधुव्रतम् शोभयन्तम् मनस्तासाम् संस्मयामीक्षणैः यौनोभिन्नदेहाभिः संसक्ताभिः परस्परम् विचित्राम्बरभूषाभिः गोपनारीभिरावृतम् प्रभिन्नाञ्जलकालिन्दी जलकेलीकलोत्सुकम् योधयन्तम् क्वचिद्गोपान् व्याहरन्तम् गवाम्बरम् कालिन्दीजलसंसर्गी शीतलानिलकम्पिते कदम्बपादपच्छाया स्थितमने क्वचित् रत्नभूधरसंलग्न रत्नासनपरिग्रहम् कल्पपादपमध्यश्च हेममण्डपिकागतम् वसन्तकुसुमामोद सुरभिकृतजिङ्मुखम् गोवर्धनगिरौ रम्ये सदासदसोत्सुकम् सव्यहस्ततलेन्यश्च गिरिवर्याटपत्रकम् खण्डिताखण्डलोन्मुक्त मुक्तासारघनाघनम् वेणुवाद्यमहोल्लास कृतहंकारनिस्वरैः समत्सैरन्मुखैः शश्वत् गोकुलैरविवीक्षितम् कृष्णमेवानुगायद्भिः तच्चेष्टावशवर्तिभिः दण्डपाशोद्यतकरैः गोपालैरुपशोभितम् नारदाद्यैर्मुनिर्श्रेष्ठैः वेदवेदाङ्गपारगैः प्रीतिसुस्निग्धया वाचा स्तूयमानम् पुरस्कृतम् य एवम् चिन्तयेदेवम् भक्त्या संस्तौति मानवः त्रिसन्ध्यम् तस्य तुष्टौसौ तदातीवरमीक्षितम् राजवल्लभतामेति भवेत् सर्वजनप्रियः अचलाम् श्रियमाप्नोति सावाग्री जायते ध्रुवम् इति श्रीनाथपञ्चरात्रे ज्ञानामृतसारे चतुर्थरात्रे गोपालस्तवराजः। श्रीगणेशाय नमः। पार्वत्युवाच कैलासे शिखरे रम्ये गौरी पृच्छति शङ्करम् ब्रह्माण्डाखिलनाथस्त्वम् सृष्टिसंहारकारका त्वमेव पूज्यसे लोके ब्रह्मविष्णुसुरादिभिः नित्यम् पठसि देवेश कस्य स्तोत्रम् महेश्वर आश्चर्यमिदमत्यन्तम् जायते मम शङ्कर तत्प्राणेश महाप्राज्ञ संशयम् छिन्दि शङ्कर श्रीमहादेव उवाच धन्याधिकृतपुण्याधि पार्वतीम् प्राणवल्लभे रहस्यातिरहस्यम् च यत्पृच्छसि वरानने श्रीस्वभावान् महादेवी पुनस्त्वम् परिपृच्छसि गोपनीयम्